येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्य गुणो विभुर्विजयतेतराम्। दृ इति प्रेषयतु भो। दृ एवं दृभये इति ततः वयं ह्यः आरब्धवन्तः। तर्हि समस्या जाता। तर्हि अत्र वयम् इदानीं तस्य प्रक्रियया सह वयम् आरम्भं कुर्मः। दृ इति धातु दृ इति धातु भवति। तत्र तद्वयं धातु पाठं वयं ह्यः दृष्टवन्तः। दृभये अस्य ह्रस्वः भवति। तदनन्तरं किप्पु प्रत्ययः, धातोः ह्रस्वः, अभ्याससंज्ञा, उरत्, एतत् सर्वं भवति। तर्हि ततः आरम्भं कुर्मः। दृ एतत् भवति। दृ इति भवति। प्रथमं तु धातोः ह्रस्वः भवति न। दृ इति भवति। पिप्प पिप्प। तदनन्तरं धातोः ह्रस्वः। धातोः ह्रस्वः भवति चेत् कथं भवति? दृ दित्वं दृ इति भवति। उरत् दित्वं भवति। अभ्याससंज्ञा भवति उरत्। उरत् इति भवति चेत् किं भवति? हलादिशेषः भवति चेत् दृ इति भवति। दृ इति भवति। रैट्। दृ इति भवति चेत् ततः पुनः अग्रे ह्रस्वस्य पितिकृति तुक्कागमः अनुबन्धलोपः ददृत् इति भवति। ददृत् इति प्रातिपदिकं भवति। रैट्। ददृत् इति प्रातिपदिकं। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपे ददृत् इति भवति। ददृत् इति प्रथम एकम्। ददृत् ददृतौ ददृत् ददृतौ ददृतः इति सिद्धरूपं भवति। ददृत् ददृतौ ददृतः इति सिद्धरूपं। तावदेव तत्र अस्ति। तदनन्तरं पुनः अग्रे गच्छामः वयं। दृभये अस्य ह्रस्वस्य दीर्यति ददृत्। ध्यायतेः सम्प्रसारणं च। तत्र ध्यायतेः सम्प्रसारणं च। धी कः धातुः अस्ति? ध्यै। ध्यै चिन्तायां। ध्यै। ध्यै चिन्तायाम् इति धातु। ध्यै चिन्तायाम् इति धातोः तत्र किं भवति? ध्यायतेः सम्प्रसारणं च इति। पूर्वं सम्प्रसारणनिषेधः आसीत्, अत्र सम्प्रसारणं करोति। ध्यै इति आदेश उपदेशे अशिति। आदेश उपदेशे अशिति इति सूत्रेण तत्र किं भवति? आकारादेशः भवति खलु। आत्वमिदीयते। ध्यै इति भवति। किप्प ध्यै किप्प। तदनन्तरम् आदेश उपदेशे अशिति इति सूत्रेण आकारादेशः अनुबन्धलोपः ध्या इति भवति। यकारस्य सम्प्रसारणं भवति। यकारस्य सम्प्रसारणं भवति चेत् किं भवति? रैट्। इति भवति। ध इ आ इति भवति। सम्प्रसारणाच्च इति सूत्रेण
तत्र किं भवति पूर्वरूपे एकादेशः भवति तर्हि ध ध इ इति भवति धि इति भवति सम्प्रसारणाच्च इति सूत्रेण धि इति भवति हलः हलः इति सूत्रं वयं स्मरामः हलः इति सूत्रेण तत्र किं भवति इकारस्य दीर्घः भवति इकारस्य दीर्घः भवति चेत् धी इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे तत्र किं रूपं धीः इति रूपं भवति धीः इति रूपं एवं प्रक्रिया भवति धीः इति एतेन सह तत्र सः विषयः समाप्तः तत्र एतावत् पर्यन्तम् अस्ति किञ्चित् दीर्घं सूत्रमासीत् अन्येभ्योऽपि दृश्यते इति सूत्रं तत् समाप्तं भुवः सप्ञान्तरयोः इति अग्रिमं सूत्रं भुवः सप्ञान्तरयोः एतत् सूत्रं भुवः सप्ञान्तरयोः इति द्विपदं सूत्रं भुवः इति पञ्चमी एकवचनं सप्ञा च अन्तरा च सप्ञा च अन्तरा च तयोः इतरोत्तरयोगद्वन्द्वः सप्ञान्तरे इति भवति तयोः सप्ञान्तरयोः इति सप्तमी द्विवचनं क्युप् इति अनुवर्तते कृत् इति अनुवर्तते तत्र वस्तुतः इदानीम् एतस्य निवृत्तिः अस्ति तत्र किमस्ति प्रत्ययः किप् विधायक प्रत्ययः अहं पश्यामि आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति विषयः एतावत् पर्यन्तमेव अस्ति अस्मिन् सूत्रे तस्य अधिकारः नास्ति तावत् पर्यन्तं समाप्तम् अन्येभ्यो विदृश्यते इति पर्यन्तम् आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति अधिकारः समाप्तः इदानीम् अर्थभेदः अस्ति तेन प्रत्ययः परश्च आद्युतार्थश्च धातोः वर्तमाने एतावदेव तत्र अनुवृत्ति दृश्यते आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति अत्र नास्ति तर्हि तत्र एतावदेव अस्ति विवरणं तस्य तर्हि किं वदामः भवतेः धातोः भूधातोः संज्ञायाम् अन्तरे च गम्यमाने क्युप् प्रत्ययो भवति तत्र संज्ञायां नाम कस्यचित् नाम भवति चेदपि क्युप् प्रत्ययः भवति अन्तरे अन्तरा नाम मध्यस्थः मध्यस्थः हिंदी भाषायां बिचैला इति वदति किमित्युक्ते मध्यस्थः तटस्थः यदा यः कोऽपि मध्ये स्थित्वा यत्र कुत्रापि वादविवादादिकं भवति तर्हि प्रतिभू इत्यादि शब्दः भवति तस्य कृते सः तटस्थः भवति तादृशार्थे तदेव अन्तरा इति संज्ञार्थे अन्तरार्थे च गम्यमाने क्युप् प्रत्ययः भवति विभुर्नाम कश्चित् नाम अस्ति अन्तरे प्रतिभूः इति धनिकाधर्मर्णयोरन्तरे यः तिष्ठति सः प्रतिभूः इति तत्र किञ्चित् विवरणं दत्तमस्ति भवन्तः द्रष्टुं शक्नुवन्ति धनिकाधमर्णयोरन्तरे यः तिष्ठति सः प्रतिभूरिति उच्यते इति धनिकः अधमर्णः एकयोः ते कोऽपि वार्तां करोति म्यूट् करोतु भो मां को-होस्ट् कुर्वन्तु एकवारं कृतवान् अनवधानेन भवति अहं जानामि अनवधानेन भवति भवतेः धातोः संज्ञायाम् अन्तरे च गम्यमाने क्युप् प्रत्ययः भवति इति उक्तं तत्र तत्र किं पश्यतु तत्र मित्रभूः नाम कश्चित् इति सिद्धान्तकौमुद्यां विवरणं तदेव धनिकाधमर्णयोरन्तरे यस्तिष्ठति विश्वासार्थं स प्रतिभूः इति विट्नेस् इति तस्मिन् अर्थे धनिकाधर्मर्णयोरन्ते यः तिष्ठति विश्वासार्थं स प्रतिभूः इति तत्र शब्दद्वयं मित्रभूः नाम कश्चित्
मित्रभू इति कस्यचित् नाम अस्ति मित्रभूः इति मित्रपूर्वक भूधातु किमपि नास्ति तत्र सर्वं सामान्यं न मित्रशब्दः भवति मित्रशब्दात् किं भवति मित्र इति शब्दः भवति तस्मात् भूधातुः भवति तस्मात् प्रत्ययः भवति राइट मिलित्वा किं भवति मित्र मित्रभू किप् लोपः भवति सुप्रत्ययः भवति सुप्रत्ययस्य रुक्ते विसर्गे मित्रभूः इति सिद्धरूपं भवति एतावदेव अस्ति मित्रभूः इति मित्रभूः मित्रभुवौ मित्रभुवः इति सिद्धरूपं भवति मित्रभूः मित्रभुवः मित्रभुवौ मित्रभुवः कस्यचित् नाम अस्ति एवं धनिकाधर्मणयोः यः भवति सः प्रतिभू इति भवति तत्रापि एवमेव अस्ति कुत्रचित् किमपि नास्ति प्रति इति भवति अनन्तरं प्रति इति भवति अनन्तरं भू भवति बस् तावदेव तस्मात् किप् प्रत्ययः भवति किप् प्रत्ययस्य लोपे सति प्रति भू इति भवति तस्मात् सुप्रत्ययस्य अनन्तरं प्रतिभूः इति सिद्धरूपं भवति प्रतिभूः इति सिद्धरूपं भवति तावदेव अस्ति प्रतिभूः इति तावदेव विप्रसंभ्यो ड्वसप्ज्ञायाम् इति अग्रिमं सूत्रं सूत्रं किमस्ति अग्रिमं सूत्रं विप्रसंभ्यो ड्वसप्ज्ञायाम् इति अस्ति प्रत्ययः कः प्रत्ययः विधीयते डु प्रत्ययः विधीयते डु इति प्रत्ययस्य वैशिष्ट्यं नाम डु इति चुटु इति सूत्रेण डकारस्य संज्ञा भवति डित् अस्ति इति कृत्वा डकारः इत् भवति डकारः इत् भवति इति कृत्वा किं भवति टेः इति सूत्रेण टि लोपः भवति इति तस्य वैशिष्ट्यं तत्र तद् डु प्रत्ययस्य लाभः एषः तत्र किं किं भवति टेः इति सूत्रेण टि लोपः भवति इति वैशिष्ट्यं किं सूत्रार्थं तत्र पश्यामः भ्यः वि अनन्तरं प्र अनन्तरं सम एते उपसर्गाः एतेभ्यः परे भूधातोः डु प्रत्ययः भवति असप्ज्ञायां डु असप्ज्ञायाम् इति अस्ति विप्रसंभ्यः डु असप्ज्ञायाम् इति त्रिपदं सूत्रं वि प्र सम डु असप्ज्ञायां सप्ञेतरार्थे भुवः इति वर्तते वि प्र सम इत्येवं पूर्वात् भवतेः धातोः डु प्रत्ययः भवति न चेत् संज्ञा गम्यते संज्ञा यत्र नास्ति संज्ञार्थः यत्र नास्ति तत्र एतत् काशिकायाः अर्थः पश्यतु भुवः इति वर्तते वि प्र सम इत्येवं पूर्वात् अर्थात् भूधातोः पूर्वं के उपसर्गाः भवितुमर्हन्ति वि प्र सम एतेभ्यः यदि भूधातुः भवति डु प्रत्ययः भवति परन्तु कंडीशनल अस्ति तत्र किमस्ति न चेत् संज्ञा गम्यते संज्ञार्थे न गम्यमाने संज्ञार्थः गम्यते चेत् न भवति तत्र अयं प्रत्ययः न भवति तत्र तु भिन्नः तत्र डु प्रकरणे मितद्रवादिभ्यः उपसंख्या तत् वार्तिकमस्ति येभ्यः भुवः डुः स्यात् न तु संज्ञायाम् इति कौमुदी सिद्धान्तकौमुद्याम् एवमस्ति पश्यतु येभ्यः भुवः डुः स्यात् न तु संज्ञायाम् इति अस्ति तत्र इदानीं किमस्ति तत्र किं द्रष्टव्यमस्ति कानि उदाहरणानि सन्ति कानि उदाहरणानि सन्ति विभुः इति उदाहरणं विभुर्व्यापकः विभुर्व्यापकः इत्यर्थे व्यापकार्थे विभु शब्दः भवति वि पूर्वक भू इति धातुः भवति
तत्र डुप् प्रत्ययः भवति। पश्यामः, प्रक्रियां पश्यामः। विभूर्व्यापकः इति अस्ति। विभूर्व्यापकः अस्ति, विभुः इति अस्ति, ह्रस्व उकारान्तशब्दः अस्ति। भूधातु वयं जानीमः। तत्र पश्यामः, वि इति उपसर्गः, भूधातु, प्रत्ययः कः अस्ति? डु। डु प्रत्ययः। तर्हि वि अनन्तरं भू अनन्तरं उ एवं भवति। सत्यं खलु? वि भू इति भवति। डित् अस्ति, डित् अस्ति इति कृत्वा किं भवति? किं भवति? एतस्य टिलोपः भवति। टिलोपः भवति चेत् एवं भवति। तर्हि मिलित्वा किं भवति? विभु इति भवति। प्रत्ययः, सुप्रत्ययः, ऋत्वम्, अनन्तरं विसर्गः। तर्हि किं रूपं भवति? विभुः। विभुः नाम व्यापकः इत्यर्थः। कथं सिद्धरूपं भवति? विभुः विभू विभुः विभुवौ विभुवः इति सिद्धरूपं भवति। विभुः उवङ् भवति खलु? विभुः विभुवौ विभुवः इति सिद्धरूपं भवति। तत्र तत्र एवं भवति। तत्र किमस्ति इत्युक्ते तत्र वस्तुतः यणादेशः भवितुमर्हति। वि भू औ इति भवति चेत् यणादेशः भवितुमर्हति। तत्र परन्तु न भूसु धियोः इति तत्र निषेधः अस्ति। तेन कारणेन पुनः अचिष्णु धातु भ्रुवां योर् यङ् उवङौ इति सूत्रेण उवङ् आदेशः भवति। विभुवौ इति सिद्धरूपं भवति। विभुवौ विभुवः इति सिद्धरूपं भवति। अग्रिमम् अस्ति। अग्रिमम् उदाहरणं किमस्ति? प्रभुः स्वामी। प्रभुः स्वामी। स्वामी इत्यर्थे तत्रापि किमपि नास्ति। तत्र एतदेव भवति न। प्रवि वि इत्यस्य स्थाने प्र भवति। प्र भू डु अभवत्। प्र अनन्तरं तत्र अनुबन्धलोपः टिलोपः प्रभु अभवत्। सुप्रत्ययः, सुप्रत्ययः प्रभुः इति रूपं भवति। प्रभुः एवं। नेक्स्ट् किम् अस्ति? अग्रिमरूपमस्ति प्रभुः। प्रभुः प्रभुवौ प्रभुवः इति सिद्धरूपम्। अग्रिमम् उदाहरणमस्ति शम्भुः। शम्भुः, शम्भुः नास्ति, शम्भुः इति अस्ति। जनिता इत्यर्थः। यः उत्पन्नं भवति, जनिता इत्यर्थे शम्भुः इति शब्दः भवति। सम उपसर्गपूर्वक भूधातु तस्मात् डु। डु प्रत्ययस्य अनुबन्धः एवं भवति। तर्हि शम्भु इति भवति खलु? शम्भु ह्रस्वः एतत् सर्वं यथा पूर्वं भवति। शम्भु इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वम् अनन्तरं विसर्गः किं भवति रूपं? शम्भुः। किमर्थं दीर्घः भवति? ह्रस्वः आवश्यकः। शम्भुः इति रूपं भवति। रैट्। शम्भुः शम्भुवौ शम्भुवः इति सिद्धरूपं भवति। विभुर्व्यापकः। तर्हि उदाहरणानि किनि? विभुभ्यः भुवोडु स्यान्नतु संज्ञायां विभुर्व्यापकः शम्भुः जनिता। संज्ञायां तु विभुः नाम कश्चित्। संज्ञार्थे तु एवं ह्रस्वः डु प्रत्ययः इत्यादिकं न भवति। तत्र संज्ञायां तु वि तत्र किं भवति? क्युप् प्रत्ययः भवति। वि उपसर्गपूर्वक भूधातु तस्मात् क्युप् प्रत्ययः विभूः इति रूपं भवति। संज्ञार्थे यदि कस्यचित् नाम अस्ति चेत् विभूः नाम कश्चित्, संज्ञायां तु विभूः नाम कश्चित्। मितद्वादिभ्यः उपसंख्यानम् इति वार्तिकम्। मितद्वादिभ्यः
मितद्रुवादिभ्यः इति अस्ति मितद्रु अस्ति मितद्रुवादिभ्यः इति अस्ति तत्र मुद्रणं स्पष्टता नास्ति मितद्रुवादिभ्यः उपसंख्यानम् इति वार्तिकमस्ति मितद्रुवादिगणः मितद्रुवादिगणे तत्र पठितशब्देभ्यः मित अम् तत्र मितं द्रवति इति मितद्रुः मितं द्रवति इति मितद्रुः मितं द्रवति इति मितद्रुः इति शब्दः तस्मात् कथं भवति तस्मात् किं भवति वार्तिकम् उपसंख्यानं डु प्रत्ययः भवति इति अर्थः द्रु धातु कः धातुः अस्ति द्रु धातु गतौ द्रु धातु भवति द्रु इति आगच्छति द्रु किमर्थं द्रु इति न आयाति द्रु तत्र पश्यतु द्रु कस्मिन् अर्थे अस्ति द्रु धातु द्रवति गत्यर्थे गत्यर्थे अस्ति द्रवति तत्र पश्यतु एवं धातुः अस्ति द्रु मितं मितं ध्रुवति इति अस्ति न मितं ध्रुवति तर्हि कथं भवति मितं ध्रुवति मित अम् है ना मित अम् मित अम् द्रु तत्र एतत् पश्यामः वयं अलौकिकविग्रहः द्रु अनन्तरं दु इति अलौकिकविग्रहः डु इति अलौकिकविग्रहः मित अम् द्रु दु इति अलौकिकविग्रहः भवति तत्र किं भवति मितद्रु इति भवति तत्र समासः भवति तदनन्तरं पुनः किं भवति मिलित्वा तत्र उपपदसमासः उपपदसमासोत्तरम् अम् प्रत्ययस्य लोपः तर्हि मितद्रु इति भवति तस्मात् भवति राइट तेः लोपः मितद्रु इत्येव भवति तेः लोपः भवति चेत् मितद्रु इत्येव भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य पुनः ऋत्वे पुनः विसर्गे तत्र पुनः किं रूपं भवति मितद्रुः इति रूपं भवति मितं द्रवति इति मितद्रुः एवमेवं शतद्रुः शतं द्रवति इति शतद्रुः तत्र गणे अस्ति मितद्रुवादि गणे अस्ति शतं शतं द्रु इति तत्रापि किमपि न तत्र एतदेव सेम् शत अम् द्रु दु शतद्रु शतद्रु सुप्रत्ययः ऋतुविसर्गे शतद्रुः इति रूपं भवति शम्भुः मितद्रुवादि इत्यस्य उदाहरणमस्ति शम्भुः इति शब्दः अस्ति तत्रापि एवमेवम् अस्ति शम् उपसर्गपूर्वक शम् पूर्वक भू शम् पूर्वक भू दर्शनीयं वा आवश्यकता नास्ति खलु शम भू अनन्तरं दु एवं भवति शम्भु इति रूपं भवति शम्भुः शम्भुः इति रूपं भवति तत्र अन्तर्भावित न्यर्थः अत्र भवति शम्भुः इत्यत्र शम भावयति इत्यर्थे भूधातोः अन्तः निच्चस्ति अन्तर्भावित न्यस्तस्ति तेन कारणेन कल्याणं करोति कारयति इत्यर्थे भवति तत् तदेव अन्तर्भावित न्यत् इति भवति तत्र भवति इति अपेक्षया भावयति इत्यर्थः भवति शम्भुः इत्युक्ते कल्याणं करोति अनन्तरं कल्याणं करोति इत्युक्ते तस्य अर्थः कः कल्याणं कारयति सर्वेषाम् इत्यर्थः तदेव अन्तर्भावित न्यर्थः अत्र भवति इति उक्तम् अत्र अन्तः
भूधातोः अन्तः ण्यर्थः अस्ति, णिच् प्रेरणार्थे प्रयोजकक्रियार्थः अस्ति तत्र इति अवश्यम् अवगन्तव्यम्। अन्तर्भावितण्यर्थो अत्र भवति इति अस्ति। इति तावत् तत्सूत्रं समाप्तं। विप्रसंभ्यो ड्वसंज्ञायाम् इति सूत्रस्य विवरणं तत्र समाप्तम्। इदानीं वयम् अग्रे गच्छामः। धः कर्मणि ष्ट्रन् प्रत्ययः अस्ति कः? ष्ट्रन्। ष्ट्रन् इति प्रत्ययः सर्वं भवन्तः जानन्ति। तत्र ष्ट्रन् इति भवति। एतादृशरूपाणि अस्माकं परिचितरूपाणि सन्ति एव। पश्यामः। धः कर्मणि ष्ट्रन्, थेटः थाञश्च कर्मण्यर्थे ष्ट्रन् स्यात्। पश्यतु, थः कर्मणि ष्ट्रन् इति त्रिपदं सूत्रम्। थः कर्मणि ष्ट्रन् इति त्रिपदं सूत्रम्। ष्ट्रन् ष्ट्रन् इत्यत्र अनुबन्धानां लाभः कः? शकारग्रहणेन शकारः इत् भवति, शकारः इत् भवति इति कृत्वा षिद्गौरादिभ्यश्च इति सूत्रेण तत्र किं भवति? तत्र षित्वं भवति, तत्र ङीप् भवति। शकारस्य तत्र एतद् भवति, तस्य पुनः अवशिष्यते। किम् अवशिष्यते? तत्र शकारः निर्गच्छति इति कृत्वा पुनः टकारस्य स्थाने तकारः भवति। तर्हि किं? नकारस्य अनुबन्धलोपः भवति, इत्संज्ञालोपः आलभ्य। तर्हि अवशिष्यते किं? त्र त्र इति अवशिष्यते। ष्ट्रन् इति प्रत्यये अनुबन्धलोपानन्तरं ष्ट्रन् इति प्रत्यये अनुबन्धलोपानन्तरं त्र इति अवशिष्येत। धः इति उक्तमस्ति। धः इत्यस्य कः अर्थः? धः इत्युक्ते धा शब्दस्य पञ्चम्यन्तम् इत्युक्ते धेट् धातु धान्य धातु एतयोः द्वयोः ग्रहणं कर्तव्यम्। धयतेः दधादेश्च कर्मणि कारके, कर्मणि अर्थे अस्ति, कर्मणि कारके ष्ट्रन् प्रत्ययः भवति इति सूत्रार्थः। धयतेः दधातेः दो धातुद्वयम् अत्र गृहीतमस्ति। किं किम् अस्ति? धेट् पाने दुधाय धारण अनन्तरं धेट् थेट् धातु, अनन्तरं कः धातुः अस्ति? धेट् पाने, बहुवारं दृष्टम् अस्माभिः। थेट् पाने, अनन्तरं धान्य दुधान्य धारणपोषणयोः। तत्र यदि अर्थद्वये तत्र किं भवति? कर्मणि कर्मणि किं भवति? कः प्रत्ययः भवति? ट्रन् इति प्रत्ययः भवति। ट्रन् इति प्रत्ययः भवति, रैट्? प्रक्रियां पश्यामः। अहं पश्यामि धातुपाठस्य आवश्यकता नास्ति। यदा यदा धात्री इति यदा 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 स्टेप् मदर् इत्यादिकम् अर्थे भवति खलु धात्री इति, यः माता इव उपमाता इत्यर्थे धात्री इति शब्दः भवति। तत्र धात्री इति भवति। यदि तत्र पुरातनकाले एवमपि आसीत्, यदा सम्प्रदायः आसीत्, यदि कस्यापि शिशुः जातः, तस्य दुग्धं नास्ति, स्तन्यं नास्ति, तर्हि अन्यस्मात् स्वीकृत्य पाययति, तर्हि सा का भवति? सा धात्री भवति, सा धात्री भवति। तथा तादृशसम्प्रदायः। तर्हि तस्मिन् अर्थे धात्री इति शब्दः भवति। यदा उपमाता इति चिन्तयतु, तर्हि तत्र धा इति भवति। धा धातु, तत्र धा धातोः तत्र धीयते असौ इति विग्रहवाक्यमस्ति। धीयते असौ इत्यर्थे तत्र धेट् धातु, धेट् धातोः तत्र किं भवति? आदेश उपदेशे अशीति। मूलधातुः किं भवति?
धेट् पाने एवमस्ति धातु तद् भवन्तः अवगच्छन्तु। परन्तु तत्र टकारस्य लोपः भवति आदेशे उपदेशे अशिति इति एतद् भवति धा धा अनन्तरम् इदानीं कः प्रत्ययः अरे ष्ट्रन् एतत् मुद्रणं बहु कष्टमस्ति ट्र रैट् आगतम् स्ट्रन् इति भवति स्ट्रन् इति प्रत्ययः धा धातोः अनेन सूत्रेण स्ट्रन् इति प्रत्ययः भवति कर्मणि प्रयोगः भवति खलु दीयते असौ इति स्ट्रन् प्रत्ययः भवति अनुबन्धलोपः भवति चेत् षकारस्य लोपः भवति षकारस्य लोपः भवति चेत् पुनः किं भवति त्र था त्र त्र धात्र इति भवति मिलित्वा धात्र धात्र न धात्र इति भवति किं भवति षिद्गौरादिभ्यश्च इति सूत्रेण कः प्रत्ययः भवति षिद्गौरादिभ्यश्च इति सूत्रेण नीष् प्रत्ययः नीष् प्रत्ययः नीष् प्रत्ययः भवति तर्हि तत्र नीष् प्रत्यये षिद्गौरादिभ्यश्च इति सूत्रं स्मरतु षित् तदर्थमेव तत्र धात्र तदनन्तरं किं भवति ई भवति यस्येति च इति अकारलोपः यस्येति च इति अकारलोपः भवति तर्हि धात्री इति रूपं भवति रैट् प्रकार उत्तर अकारस्य लोपः यस्येति च इति सूत्रेण तर्हि धातृ इ कथं भवति यदि अकारलोपः भवति चेत् किं भवति एवं भवति खलु एवं भवति धातृ इ धात्री इति भवति धात्री इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घः सुतिस्य वृत्तं हल इति सूत्रेण लोपे धात्री इति रूपं भवति रैट् धात्री जनन्यामलगी वसुमत्युपमादृशु इति अस्ति तत्र धात्री शब्दस्य कस्मिन् कस्मिन् अर्थे प्रयोगः अस्ति धात्री शब्दस्य कस्मिन् कस्मिन् अर्थे धात्री नाम जननी आमलकी वसुमती वसुमती नाम पृथ्वी उपमाता धायी इत्यादिषु अर्थेषु कः प्रत्ययः प्रयोगः भवति एतस्य प्रयोगः भवति तदेव तत्र अमरकोशः दत्तः धात्री जनन्यामलगी वसुमत्युपमातृषु इति तत्र अग्रिमं सूत्रं दीर्घं सूत्रमस्ति सूत्रस्य उच्चारणं बहु सरलमस्ति सूत्रमेवमस्ति दाप नि शसा यु युजा स्तु तुदा सी सिचा मिहा पता दश नः एतेभ्यः धातुभ्यः करणार्थे ष्ट्रन् प्रत्ययः भवति इति सूत्रार्थः करणार्थे अस्ति केभ्यः धातुभ्यः दाप नि शस यु युज स्तु तुदा सी सिच मिह पत दश नः एतेभ्यः धातुभ्यः करणार्थे किं भवति ष्ट्रन् प्रत्ययः भवति बहूनि रूपाणि भवन्तः जानन्ति तत्र दात्रं नेत्रम् इत्यादि बहूनि रूपाणि सन्ति वयं जानीमः तेन कारणेन तत्र सूत्रं कदाचित् नवीनमस्ति परन्तु अत्र ये शब्दाः सन्ति एते सर्वे शब्दाः अस्माकं चिरपरिचितशब्दाः तत्र पश्यतु काशिका दापुलवने नीञप्रापणे शसुहिंसायां युमिश्रणे युजिर्योगे ष्टुञ्जस्तुतौ तुतव्यथने शिञ्जबन्धने शिजिरक्षरणे विहसेचने पत्रगतौ
दंश दंशने नः बंधने एतेभ्यः धातुभ्यः करणे कारके ष्टन् प्रत्ययः भवति इति सूत्रार्थः। सूत्रार्थः किञ्चित् दीर्घः सूत्रार्थः, एतावत्पर्यन्तं सूत्रार्थः अस्ति। सिद्धान्तकौमुद्यां दावातेः ष्टन् स्यात् करणे अर्थे इति एतावत् उक्तमस्ति। तत्र प्रथमम् उदाहरणद्वयम् एतेन सह अस्ति, अन्य उदाहरणानि अग्रिमसूत्रेण सह भवति। अग्रिमसूत्रेण सह भवति। प्रथमम् उदाहरणं किमस्ति? दात्रम्। कर्तयति, येन कर्तनं करोति, दात्रम् इत्युक्ते, दात्रम् इत्युक्ते किं तदि कर्तनस्य कृते चाकु तादृश दात्रम् इति। यदा अहं पश्यामि तत् लवित्रं दात्रम् इत्यादिकं क्षेत्रेषु यदा कर्तनादिकं करोति न, धान्यादीनां लवणादिषु यस्य उपयोगः भवति तद् अस्ति। तत्र कः धातुः अस्ति? दापलवने। दापलवने एवमस्ति धातु। दापलवने इति धातु। दाति दातः दान्ति, दासि दाथः दाथा, दामि दावः दामः इति धातु। धातोः तत्र एकवारं प्रक्रियां पश्यामः वयं। धातु दापि तत्र दा इति अवशिष्यते। कः प्रत्ययः? ट्रन् प्रत्ययः भवति। तर्हि अनुबन्धलोपे किं भवति? दात्र इति भवति। दात्र इति दान्ति अनेन इति दात्रं करणार्थे अस्ति। करणार्थे अस्ति दान्ति अनेन, दान्ति अनेन इति दात्रं। तर्हि त्र मिलित्वा दात्र प्रत्ययः अतो अम्। अमिपूर्वः दात्रम् इति सिद्धरूपं भवति। रैट्? अभवत्? दात्रम् इति नपुंसकलिङ्गं रूपं दात्रम् इति। नीयते अनेन, नीयते अनेन इति किं भवति? नेत्रम्, अङ्घ, अङ्घ, नेत्रम्। तत्र नेत्रम् इत्यस्य यदा मन्थनं करोति खलु, मन्थनं करोति खलु, मन्थनं करोति तत्र यः रज्जुः उपयोगं करोति तस्यापि नेत्रम् इति शब्दः प्रयोगः अस्ति। मन्थनरज्जुः, मन्थनरज्जुः मन्थनं करोति तस्यापि नेत्रम् इति अस्ति। तत्र नीञ्यप्रापणे इति धातु। नीञ्यप्रापणे इति धातु। तत्र नी अनन्तरं ष्ट्रन्, ष्ट्रन् इत्यत्र अहम् एतावदेव करोमि, भवन्तः जानन्ति इदानीं। तत्र किं भवति तदनन्तरं सार्वधातुक अर्धधातुकयोः इति गुणः भवति। गुणः भवति चेत् ने अनन्तरं त्र मिलित्वा नेत्र इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य अमादेशे अमादेशे पूर्वरूपे नेत्रम् सरलम्। नेत्रम् इति उदाहरणद्वयं तत्र उक्त्वा इदानीं किञ्चित् अग्रे एक नियमः इतोपि अस्ति। तदनन्तरम् अग्रे अन्य उदाहरणानि दाप अभवत्, नी अभवत्। अग्रिमं सूत्रं (3 1 6 3). किमस्ति? ति तु त्र तथ सि सु सारकसेषु इति अस्ति सूत्रम्। ति तु त्र तथ सि सु सारकसेषु च विचित्रं सूत्रमस्ति। ति तु त्र तथ सि सु सारकसेषु च। ति तु त्र त ध सि सु सर
का सा एतेभ्यः कृत् प्रत्ययेभ्यः किं भवति इट् आगमस्य निषेधः क्रियते अनेन सूत्रेण इट् आगम निषेधः क्रियते इट् कृति तत्र अनुवृत्तिः अस्ति तत्र पश्यतु नेड्वशि कृति नेड्वशि कृति तर्हि कृति न इट् नेड्वशि कृति इति सूत्रात् अनुवर्तते इट् निषेध विधायकं सूत्रम् अत्र त्रा इति अस्माकं कृते आवश्यकमस्ति ति तु त्रा ता था सि सु सारा का सा इत्येतेषु कृत्सु इडागमः न भवति इति अस्ति अस्माकं तत्र सर्वं द्रष्टव्यं नास्ति अस्माकं त्रा इति भागः द्रष्टव्यः अस्ति कारणम् अत्र त्रा इति विषयः भवति खलु त्रा इति विषयः भवति यदा उदाहरणाय येषां दशानां कृत्प्रत्ययानाम् इट् न स्यात् इति सूत्रार्थः पश्यतु येषां दशानां कृत्प्रत्ययानाम् इट् न स्यात् सूत्रार्थः स्पष्टः जातः किमस्ति येषां दशानां कृत्प्रत्ययानाम् इट् न स्यात् इट् प्रत्ययः न भवति इत्यर्थः पश्यामः तत्र किं किमस्ति तत्र एकैकं पश्यामः प्रथमम् उदाहरणमस्ति शस्त्रं योत्रं योक्त्रं स्तोत्रं तोत्रं सेत्रं सेक्त्रं मेढ्रं पंचम पत्रं दंष्ट्रा किमस्ति अग्निवं किमस्ति नध्री इति अस्ति अन्तं दृष्टवान् अहं पूर्वकृतं प्रकरणस्य पश्यतु श्वः समाप्तं भवति पश्यामः प्रथमधातुः कः अस्ति शस्त्रम् इत्यत्र कः धातुः अस्ति पूर्वं दृष्टमस्ति खलु अस्माभिः एवं शसु शसुहिंसायाम् इति धातुः अस्ति शंसति शसति शसति शसदः शसति शसुहिंसायाम् इति धातुः अस्ति प्रक्रिया बहु सरला अस्ति अत्र विशेषतया किमपि न करणीयमस्ति कः धातुः श श इत्येव भवति शस इति भवति खलु शस शस इति धातुः भवति शस धातोः किं भवति अनेन सूत्रेण गाम्नी श सा युयुज स्तुतुतु इति सूत्रेण ष्टन् प्रत्ययः भवति ष्टन् प्रत्ययः भवति ष्टन् प्रत्ययस्य अनुबन्धलोपे तत्र किं भवति त्रा इति भवति इदानीं त्रा परे अस्ति चेत् अर्धधातुकस्य इड्वलादेः इति सूत्रेण इडागमः भवितुम् अर्हति अर्धधातुकस्य इड्वलादेः इति वलादि इट् आगन्तुं शक्नोति तस्य त्रि तु त्र त थ सि सु सर कसेषु च इति सूत्रेण तस्य निषेधः क्रियते तेन किं भवति अत्र एतावदेव भवति सुप्रत्ययः शस्त्रं नाम आयुधम् इत्यर्थः करणार्थे अस्ति खलु शस्यते अनेन तर्हि किं भवति अमादेशः शस्त्रम् इति सिद्धरूपं भवति राइट शस्त्रं शस्त्रे शस्त्राणि अग्रिमम् उदाहरणं किमस्ति योत्रम् योत्रम् इत्युक्ते किमस्ति युवन्ति अनेन येन बन्धनं करोति युमिश्रणे कः धातुः अस्ति युमिश्रणे अमिश्रणे च
यु मिश्रणे अमिश्रणे च इति यु बन्धनेपि अस्ति तत्र यु यौति तत्र किं भवति यु अष्टन् इति भवति तस्य अनुबन्धलोपे त्रन् राइट यु त्रन् यु त्र अनुबन्धलोपे तर्हि किं भवति अत्रापि इट् भवितुमर्हति इट् निषेधः भवति यु भवति तदनन्तरं किं भवति इट् निषेधः भवति अनेन सूत्रेण तर्हि सार्वधातुकगुणः योऽत्र योऽत्र सुप्रत्ययः कः आदेशः अमादेशः किं रूपं योत्रम् अग्रिम उदाहरणं किमस्ति युञ्ज युञ्जन्त्यनेन जोडा जोडा जाता युञ्जन्त्यनेन किमस्ति योक्त्रं योक्त्रम् इति अस्ति युजिरयोगे कः धातुः युजिरयोगे युजिरयोगे इति धातुः भवति युनक्ति युङ्क्तः युञ्जन्ति इति उभयपदी अस्ति युनक्षि युङ्क्तः युङ्क्थ युनज्मि युञ्ज्वः युञ्जुमः युङ्क्ते युञ्जादे युञ्जते इत्यपि सिद्धरूपमस्ति तत्र आत्मनेपदी प्रक्रियां वदतु युज इति धातुः ष्ट्रन् प्रत्ययः युज धातु ष्ट्रन् अनुबन्धलोपे युज त्र इति भवति लघुपदगुणः अर्धधातुकबलादिलक्षण इट् भवितुमर्हति तस्य निषेधः युज लघुपथगुणः भवति खलु योजत्र लघुपथस्य इति गुणः भवति तर्हि त्र अग्रे अत्र चोः कुहित्तनेन कुत्वं भवति कुत्वं भवति चेत् यो योक्त्र त्र इति भवति पुनः चर्त्वं करिज चर्त्वं भवति चेत् योक् किमर्थम् एवं भवति योक्त्र इति भवति खलु एवं भवति योक्त्र इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य पुनः अमादेशः तर्हि पुनः किं भवति यो योक्त्रम् यस् योक्त्रम् योक्त्रम् इत्युक्ते कः अर्थः युञ्जन्त्यनेन युञ्जन्त्यनेन युञ्जति अनेन युञ्जन्त्यनेन इति योक्त्रं स्तोत्रं स्तुवन्त्यनेन इति स्तोत्रं कः धातुः ष्टुन्यस्तुतौ बहुवारं दृष्टधातुः अस्ति ष्टुन्यस्तुतौ राइट अभवत् तत्र किं भवति गुणः भवति चेत् स्तोत्र इति भवति स्तोत्रं राइट विवरणस्य आवश्यकता नास्ति खलु स्तोत्रं सुप्रत्यये अमादेशे पूर्वरूपे स्तोत्रम् इति रूपं भवति तदनन्तरं पुनः अग्रिमं रूपं किमस्ति स्तोत्रम् इत्युक्ते कः अर्थः येन तुदति
यदा यदा वयं वदामः खलु स्तोत्रम् इति यदा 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 किमपि साधनमस्ति खलु यदा वयं छिद्रमित्यादिकं कुर्मः तस्यर्थं यदुपयुज्यते स्तोत्रम् इत्युच्यते स्तोत्रम् इति उच्यते यदा दण्डः अपि स्तोत्रम् इत्युच्यते स्तोत्रवेत्रैकपाणये इत्यादिकं कुत्र अस्ति भगवद्गीतायाः तत्र अस्ति खलु कः धातुः अस्ति तुद् तुद इति धातु तुद् धातु तुद् धातु तुद् तुद् धातु अस्ति तुद् धातोः किं भवति त्र त्र तुद् त्र इति भवति इट्टागमः भवितुमर्हति निषेधः भवति तस्य तर्हि तुद् इति भवति तुद् तदनन्तरं त्र तर्हि तत्र पुगन्धलघुपदस्य इति गुणः भवति तोद् त्र खरिच इति चर्त्वं भवति तर्हि स्तोष्टुनाष्टु इत्यनेन ष्टुत्वं ततः जष्ट्वं ततः जर्त्वम् तुदधातु उपधागुणः खरिच इति भवति खलु दकारस्य आदौ स्तोष्टुनाष्टु इत्यनेन ष्टुत्वं खरिच इति चर्त्वं भवति चर्त्वेन एव लभ्यते स्तोत्र किमपि आदौ ष्टुत्वं भवति तोद त्र इति स्थिते आदौ ष्टुत्वं ष्टुत्वं किमर्थं खरिच इति साक्षात् क्रियते चेत् त इत्येव लभ्यते खलु तोद इति अस्ति दकारः तदनन्तरम् अग्रे किमस्ति चवर्गः अस्ति वा सकारः अस्ति वा तवर्ग एव वर्तते तकारः स्तोश्चुनाश्चुः अस्ति खलु स्तोश्चुनाश्चुः अस्ति खलु तर्हि अत्र प्रथमस्य तकारस्य लोपः कर्तव्यः खरिच खरिपरे एवं साक्षादेव चर्त्वं भवति साक्षात् चर्त्वं भवति मया तत्र तोक्त्रम् अस्ति इति चिन्तितं न डबल् तास् छल् वर्णस्य खर् वर्णे परे चर्त्वं भवति रैट् गच्छामः अग्रे आमां प्रत्ययः अमादेशे पूर्वरूपे तो अरे एकवर्णः न्यूनः जातः सत्यं न तो भवन्तः न वदन्ति तो त्र एवं भवति खलु एवं भवति एवं एवं भवति स्तोत्रम् इति तस्मात् आमादेशे पूर्वरूपे स्तोत्रम् इति रूपं भवति सिद्धरूपं कथं भवति तो त त्र म स्तोत्रम् इति भवति आमादेशे पूर्वरूपे स्तोत्रम् इति रूपं भवति अग्रिमम् उदाहरणं किमस्ति अग्रिमधातु कः अस्ति सि शिञ्बन्धने इति धातु क्षेत्रम् सिन्वन्त्यनेन सिन्वन्त्यनेन इति सिन्वन्ति अनेन इति क्षेत्रम् इत्युक्ते बन्धनं करोति येन तस्य उपकरणं यत्किमपि अस्ति सि शिञ्बन्धने इति धातु स्वादिगणे तत्र पश्यतु सिनोति सिनुतः सिन्वन्ति सिनुते सिन्वाते सिन्वते इति उभयपदी अस्ति सिनोति इति धातु भवति तत्र सी धातोः किं भवति सी धातु तत्र
किमपि नास्ति तत्र पुगन्तलघुपदस्य इति गुणः अन्य सर्वं यथा पूर्वं इडागमः भवति तस्य निषेधः भवति सेत्र सु तत्र सेत्र अम् तदनन्तरं सेत्रम् इति सिद्धं सेत्रम् इति सेत्रम् इति अग्रिममस्ति सेत्रम् सिञ्चन्त्यनेन इति सेत्रम् आम् सिञ्चन्त्यनेन इति सेत्रम् तत्र कः धातुः अस्ति षिच क्षरणे इति धातुः अस्ति षिच अस्ति मूलतः धातु परन्तु तत्र धात्वादेः शः सः इति नियमानुसारं तत्र सिञ्चति इति भवति सिञ्चति सिञ्चतः सिञ्चन्ति राइट सिञ्चति सिञ्चतः सिञ्चन्ति इति धातुः कः धातुः सिच इति धातुः भवति सिच धातोः त्र प्रत्ययः भवति सिच त्र इति भवति चेत् तत्र किं भवति इडागमः इडागमस्य निषेधः तत्र पुनः किं भवति तत्र कुत्वं भवति चौः कुः इत्यनेन सेच त्र अनन्तरं कुत्वं सेक त्र मिलित्वा सेक्त्र इति भवति सेक्त्र इति भवति तस्मात् सुप्रत्ययः अमादेशे पूर्वरूपे सेक्त्रम् इति रूपं भवति सेक्त्रम् इति भवति मेढ्रम् इति अग्रिमम् उदाहरणमस्ति यत्र मेहन्त्यनेन इति मूत्रत्यागं करोति येन इति मूत्रेन्द्रियः तेन अर्थे मेढ्रम् इति शब्दः अस्ति मूत्रेन्द्रियः इत्यर्थे मेढ्रम् इति शब्दः अस्ति तत्र धातुः अस्ति मिह धातुः अस्ति मिह सेचने धातुः मिह धातोः अयं शब्दः निष्पद्यते मेहति मेहतः मेहन्ति मेहसि मेहतः मेहथा मेहामि मेहावः मेहावः इति सिद्धरूपं भवति टु इरिगेट टु वेट टु स्प्रिंकल टु यूरिनेट एतेषु अर्थेषु मिह धातोः प्रयोगः भवति तत्र मिह त्र सिद्धरूपं एवं भवति मिह इति भवति मिह इति स्थिते तस्मात् कः ष्टन् अनुबन्धलोपे मिह त्र इडागमः इडागमस्य निषेधः भवति हकारस्य किं भवति होठः होठः इति सूत्रेण तत्र किं भवति एवं भवति खलु मिठ इति भवति मिठ इति भवति त्र भवति पुनः किं भवति पुगन्तलघु चषस्तथोर्धोर्थः इति सूत्रेण तत्र किं भवति तकारस्य धकारः तकारस्य ठकारः भवति तर्हि मिठ अनन्तरं एवं भवति रैट् ष्टुत्वं भवति ढकारः इदानीं किं भवति तत्र ठोठे लोपः ततः पूर्वं वयं पुगन्तलघुपदस्य इति कुर्मः पुगन्तलघुपदस्य मे गुणः भवति मेढ इति भवति तस्मात् किं भवति ढ्रा इति भवति रैट् मेढ ढ्रा इति भवति ठोठे लोपः इति भवति ठोठे लोपः भवति चेत् किं भवति मे ठो
ठे लोपः एवं भवति मेठ इति भवति तस्मात् सुप्रत्ययः सुप्रत्यये मे ठ्र ठ्र म इति मेठ्रम् इति भवति सुप्रत्ययसमादेशे पूर्वरूपे मेठ्रम् इति भवति तावदेव अस्ति इतोपि द्वित्रि उदाहरणानि सन्ति तत्र पत्रं भवन्तः द्रष्टुं शक्नुवन्ति पत् धातु पत् धातोः पतन्त्यनेन इति पत्रं पतन्त्यनेन इति पत्रं तत्र किं भवति पत् त्र पत्र इति सिद्धरूपं स्पष्टं दंष्ट्रा दशन्त्यनया इति दंष्ट्रा दशन्त्यनया दंश धातोः तत्र ष्टन् प्रत्ययः भवति तत्र पुनः नध्री इत्यपि एतत् उदाहरणद्वयं वयं श्वः पश्यामः अद्य वयम् अत्र तिष्ठामः शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः